अमीः त्वां सुरसङ्घाविशन्ते केचिद्भेताः प्राञ्जलयो गृणन्ते स्वस्तेत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः अमी हि त्वाम् सुर विशन्ति केचित् भीताः प्राञ्जलयः ग्रिनन्ति स्वस्ति इति उक्त्वा महर्षि सिद्ध संघाः स्तुवन्ति त्वं स्तुतिभिः पुष्कलाभिः

स्तुवन्ति त्वां पुष्कलाभिः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः अमीः त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति हमीः त्वां सुरसङ्घा विशन्ति केचिद्भीताः स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घास्तु वन्ति त्वां स्तुतिभिः पुष्कलाभिः स्वस्तीत्युक्त्वा स्तु वन्ति त्वां स्तुतिभिः पुष्कलाभिः अमीहि त्वां सुरसङ्घा प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घास्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः अमीः त्वां सुरसङ्घा विशन्ति केचिद्भीता प्राञ्जलयो गृणन्ति स्वस्तित्युक्त्वा महर्षिसिद्धसङ्घास्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः